सहस्रपात् स भूमिम् विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुम् सर्वम् यद्भूतं यश्च भव्यम् उदावृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा अथो ज्यायागश्च पौरुषः पादास्य विश्वभूतानि त्रिपादस्यामृतम् दिवि त्रिपादो द्वौ पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वम् व्यक्रामत् सासनानसने अभि तस्माद् विराट् जायत विराजो अधिपौरुषः स जातो अत्यरिच्यत पश्चाद्वमिमथ पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रेष्मयज्मः शरद्धविः सप्तास्यासन्वरिधयः सप्त समिधः कृताः देवा यद्यज्ञम् तन्वानाः अबध्नन् पुरुषम् वशम् तं यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञाः सर्वहुतः संवृतम् वृषराज्यम् पशोयश्चागिश्चक्रे वायं।